शीत प्रभाज विमे षोडशकोम प्रचोदया अ श्रीचंद्रकवचस्त्र महामंत्र भौतमर्षि अनटंद सोमो देता रीजक्ति कीलकं मम सोमग्रह प्रसाद सिद्ध्ये जपे विग सोमम् दिवज पद्मम् च मुक्ताभरणभूषणम् श्वेताश्वरथमारूढम् मेरुम् यान्तम् प्रदक्षिणम् शुभ्रम् चतुर्भुजम् देवम् केयूरमुकुटोज्ज्वलम् वासुदेवस्य नयनम् शङ्करस्य च भूषणम् एवम् ध्यात्वा च पेन्नित्यम् चन्द्रस्य कवचम् मुदा शशीपातिशिरोदेशम् फालम् पातु कलानिधिः चक्षुषी चन्द्रमापातु श्रुतिम्